हरिः ओं श्रीगुरुभ्यो नमः महापेरियवा शरणं सुन्दरकाण्डं प्रथमः सर्गः समुद्रलङ्घनं वर्सेस् 181 to 190 विताने जीवलोकस्य वितते ब्रह्मनिर्मिते बहुशः सेविते वीरैः विद्याधरगणैर्वरैः जगामवायुमार्गे तु गरुत्मानिव मारुतिः हनुमान् मेघजालानि प्राकर्षन्मारुतो यथा कालागरुसवर्णानि रक्तपीतसितानि च कपिना कृष्यमाणानि महाभ्राणि चकाशिरे प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रावृषीन्दुरिवा भाति निष्पतन् प्रविशंस्तदा प्रदृश्यमानः सर्वत्र हनुमान् मारुतात्मजः भेजेम्बरं निरालम्बं लम्बपक्ष इवाद्रिराट् प्लवमानं तु तं दृष्ट्वा सिंहिका नाम राक्षसी मनसा चिन्तयामास प्रवृद्धा कामरूपिणी अद्य दीर्घस्य कालस्य भविष्याम्यहमाशिता इदं हि मे महत्सत्त्वं चिरस्य वशमागतम् इति सञ्चिन्त्य मनसा छायामस्य समाक्षिपत् छायायां गृह्यमाणायां चिन्तयामास वानरः समाक्षिप्तोऽस्मि सहसा पङ्गुकृतपराक्रमः प्रतिलोमेन वातेन महानौरिव सागरे तिर्यगूर्ध्वमधश्चैव वीक्षमाणस्ततः कपिः ददर्श समहत्सत्त्वम् उत्थितं लवणाम्भसि